మిత్రులందరికీ నమస్కారం. భక్తి పథం 6457 ఛానల్కు స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నారాయణాయ. అస్మద్గురుభ్యో నమః. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. ఓం నమో భగవతే వాసుదేవాయ. శ్రీమద్భాగవత మాహాత్మ్యము 5వ అధ్యాయము. దుందుకారి ప్రేతతత్వమును పొందుట, ఉద్ధరింపబడుట. సూత ఉవాచ పితర్యుపరతే తేన జననీ తాడితాభృశం కవిత్తం తిష్టతి బ్రూహి హనిష్యే లత్తయా నచేత్ ఇతి తద్వాక్య సంత్రాసాత్ జనన్యా పుత్రదుఃఖతః కూపే పాతకృతో రాత్రౌ తేన సా నిధనం గతా. గోకర్ణస్తీర్థయాత్రార్థం నిర్గతో యోగ సంస్థితః న దుఃఖం న సుఖం తస్య న వైరీ నాపి బాంధవః. దుందుకారీ గృహే తిష్టత్ పంచపణ్యవధూవృతః అత్యుగ్రకర్మకర్తా చ తత్పోషణ విమూఢధీః. ఏకదా కులటాస్తాస్తు భూషణాన్యభిలిప్సవ తదర్థం నిర్గతో గేహాత్ కామాంధో మృత్యుమస్మరన్. యతస్తతశ్చ సంహృత్య విత్తం వేష్మ పునర్గతః తాభ్యో యచ్చత్సు వస్త్రాణి భూషణాని క్రియంతి చ. బహువిత్తచయం దృష్ట్వా రాత్రౌ నార్యో వ్యచారయన్ చౌర్యం కరోత్యసౌ నిత్యం అతో రాజా గృహీష్యతి. విత్తం హృత్వా పునశ్చైనం మారయిష్యతి నిశ్చితం. అతోర్ధగుప్తయే గూఢం అస్మాభిః కిం న హన్యతే. నిహత్యైనం గృహీత్వార్ధం యాస్యామో యత్ర కుత్రచిత్ ఇతి తా నిశ్చయం కృత్వా సుప్తం సంబధ్య రశ్మిభిః పాశం కంఠే నిధాయాస్య తన్మృత్యుముపచక్రముః. త్వరితం న మమారాసౌ చింతాయుక్తాస్తదా భవన్ తప్తాంగారసమూహాంశ్చ తన్ముఖే విచిక్షిపుః. అగ్నిజ్వాలాతి దుఃఖేన వ్యాకులో నిధనం గతః తం దేహం ముముచుర్గర్తే ప్రాయః సాహసికాః స్త్రియః. న జ్ఞాతం తద్రహస్యం తు కేనాపీదం తథైవ చ లోకైః పృష్టా వదంతి స్మ దూరం యాతః ప్రియో హినః. ఆగమిష్యతి వర్షేస్మిన్ విత్తలోభవికర్షితః. స్త్రీణాం నైవ తు విశ్వాసం దుష్టానాం కారయేద్బుధः. విశ్వాసే యస్థితో మూఢः స దుఃఖైః పరిభూయతే. సుధామయం వచో యాసాం కామినాం రసవర్ధనం హృదయం క్షురధారాభం ప్రియః కో నామ యోషితాం. సంహృత్య విత్తం తాయాతాః కులటా బహుభర్తృకాః. దుందుకారీ బభూవాథ మహాన్ ప్రేతః కుకర్మతః. వాత్యారూపధరో నిత్యం ధావంతశ దిశోంతరం. శీతాతప పరిక్లిష్టో నిరాహారః పిపాసితः. న లేభే శరణం క్వాపి హా దైవేతి ముహుర్వదన్. కియత్కాలేన గోకర్ణో మృతం లోకాదబుధ్యత.
अनाथं तं विदित्वैव गयाश्राद्धमचीकरत् यस्मिंस्तीर्थे तु संयाति तत्र श्राद्धमवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुम् आगतो लक्षितः परैः तत्र सुप्तं सविज्ञाय धुन्धुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः सकृन्मेषः सकृद्धस्थी सकृच्छमहिषोऽभवत् सकृदिन्द्रः सकृच्छाग्निः पुनश्च पुरुषोऽभवत् वैपरीच्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथ तमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमां किं वा प्रेतः पिशाचो वा राक्षसोऽसि सीति शंसनः सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्छैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहरेण जीवामि दैवाधीनफलोदयात् अहो बद्धो कृपासिन्धो भ्रातर्मामाशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत् गोकर्ण उवाच त्वदर्थं तु गयासिन्धो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गयाश्राद्धान्न मुक्तिश्चेत् उपायो नापरस्त्विह किं विधेयं मया प्रेत तत् त्वं वद सविस्तरं प्रेत उवाच गयाश्राद्धशतेनापि मुक्तिर्मे न भविष्यति उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्राद्धैर्न मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आतिष्ठ प्रेतनिर्भयः त्वन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च दुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न तदध्यगात् प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः तत्सर्वं कथितं तेन यज्ञातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान् ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णः स्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभाषत श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैः
धर्मरूपं तु विश्रुतं सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाज्जनाय ययुः पङ्क्वन्धवृद्धमन्दाश्च ते पिपापक्षयामय पङ्क्वन्धवृद्धमन्दाश्च ते पिपापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्ताय गोकर्णो कथयत्कथां न प्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः सप्तग्रन्थियुतं तत्रापश्यत् कीचकमुच्छ्रितं तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरूपी स्थितिं कर्तुम् अशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टम् आख्यानं धेनुजोऽकरोत् दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदोऽभूत् सशब्दं पश्यतां सताम् द्वितीयेऽह्नि तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेऽह्नि तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनश्चैव सप्तग्रन्थिविभेदनं कृत्वा सद्वादशस्कन्ध श्रवणात् प्रेततां जहौ दिव्यरूपधरो जातः तुलसीदाममण्डितः पीतवासा घनश्यामो मुकुटीकुण्डलान्वितः ननाम भ्रातरं सज्जो गोकर्णमिति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात् धन्या भागवती वार्ता प्रेतपीडाविनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सज्जः कथा चेयं करिष्यति आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः कृतं श्रवणं विदहेत् पापं पावकः समिधो यथा अस्मिन् वै भारते वर्षे सूरिभिर्देव संसदि अकथाश्राविणां पुंसां निष्फलं जन्मकीर्तितं किं मोहतो रक्षितेन सुपुष्टेन बलीयसा अध्रुवेण शरीरेण शुकशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कृमिविड्भस्म संज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्न हि यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थम् एतदेव हि साधनम् बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्त ग्रन्थिभेद कथाश्रवात् भिद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेप प्रक्षालनपटीयसि कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति
वै तस्मिन् विमानम् आगमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलम् सर्वेषां पश्यतां भेजे विमानं दुन्दुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत् कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रियाः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैः न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं भृशम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशः हतं श्राद्धमपात्रकं हतमश्रोत्रिये दानम् अनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसति ध्रुवम् गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा युयुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्णः कथामूचे तथा पुनः सप्तरात्रवतीं भूयः श्रवणं तैः कृतं पुनः कथासमाप्तौ यज्ञातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्भूवः जयशब्द नमःशब्द तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य अकरोत् स्वसदृशं हरिः श्रोतॄनन्यान् घनश्यामान् पीतकौशेयवाससः किरीटिनः कुण्डलिनः तथा चक्रे हरिः क्षणात् तद्ग्रामे ये स्थिता जीव आश्वचाण्डालजायतयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गताः तथा कृष्णेन ते नीताः गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् भ्रूमो तत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो यैः प्रीतश्च ते गर्भगता न भूयः वाताम्बुपर्णाशन देह शोषणैः तपोभिरुग्रैश्चिरकाल सञ्चितैः योगैश्च संयाति न तां गतिं वै सप्ताहगाथाश्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत्परमं पवित्रं श्रुतं सकृद्वै विदहेदघौघम् श्राद्धे प्रयुक्तं पितृतृप्तिमावहेत् नित्यं सुपाठाद पुनर्भवं च इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये पंचमोऽध्यायः।
ఓం తత్సత్. సర్వే జనాః సుఖినో భవంతు.